ॐ गुरवे सर्वलोकानां भिषजे भवरोगिनां यधये सर्वविद्यानां दक्षिणामूर्तये नमः वागर्धाविवसंवृत्तौ वागर्दप्रतिवर्तये जगतः पितरं वन्दे पार्वतीपरमेश्वरो शान्तं पद्मासनस्थं शान्तं पद्मासनस्थं शशिधरमकटं पञ्चवक्त्रं त्रिनेत्रं शोलं वज्रं च घट्गं परशुमभयदं दक्षभागे वहन्तं नागं वासञ्च घण्टां प्रलयहत अङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमनुनिभं पार्वतीशं नमामि सद्यो जातं प्रवद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाचे भवे भव त्वमां भवेद्भवाय नमः प्रलेयाचलमिन्दुकुन्ददबलं गोक्षीरभेन प्रभुं भस्माभ्यक्तमनङ्गदेहदहन ज्वालावलीलोचनं ब्रह्मेन्द्रादिमरुद्गणैश्चजपदे प्रव्यर्थितं योगिभिः वन्देऽहं सकलं गलं गर्हितं स्थानोर्मुखं पश्चिमम् ॐ श्रीमामहेश्वरस्वामिनेन नमो नमः सद्यो जातं प्रब्यामि आवाहनं समर्पयामि सद्यो जातायवेन नो नमः आसनं तमर्पयामि भवे भवेनाति पादयोः पाद्यं तमर्पयामि भवे भवस्व मां हस्तयोः अर्घ्यं तमर्पयामि भवोद्भवाय नमः मुखे आचमनयम समर्पयामि वामदेवाये नमः स्नानं ओम नमो भगवते रुद्राय ओम नम नमस्ते रुद्रमन्यवतोतशवे नमः नमस्ते अस्तसंवने बाहुभ्या मदते नमः याजयशस्यम समाजवं भव चयजनः शिवा शिरव्याया तव सजानो रुद्रमृडया याते रुद्रसुपातनुरघर पापकाशिनि तया नस्तनभाषन्दमया गिरिशन्दुजागसीः यामिशं गिरिशन्दहस्ते विभरशस्तवे शिवाङ्गिरित्रताङ्गुरमहि गंसे पुरुषं जगतो शिवेन वचधात्वा गिरिशाश्चा वदामसि यथा नः सर्वमि जगत यक्ष्मकं सुमन असतो अध्यवाचत प्रथमो देव्याभिषग हे चित्रसर्वा अञ्जम्भयन् सर्वास्त्य ख्यातधान्यः हस यत्ताम्र हत बब्रस्वमङ्गलाः एते माघं रुन्द्राभिता दिक्षु श्रसहस्रशो वैशागं हेड इमहे हसव्यापसत्पदनीलग्रीवो विलाहिताः हुतै लिङ्गपादृश्यन्न दृश्यन्न ददाहार्यः हुतैनं विश्व भूतानि स दृष्टो नमोऽस्तु नीलग्रीवाय सहस्राक्षय मेलसे हे अध ये देव्यो करं नमः प्रमंत्रन्वन भय रात्याम याच देस्त शरा च भगव पवदत्धन सहस्राक्षिशे विशेषशा न मुख शिवा नम विद्यंधन कवर्धि विशल्यों बानवी संस्वुस्त निशंगति

अस्मिन्निदेहितं नमस्ते अस्तु विश्वेश्वराय महादेवाय त्र्यम्भकाय त्रिपुरान्धकाय त्रिकाग्निकालाय कालाग्नि रुद्राय नीलकण्ठाय मृत्युञ्जजाय सर्वेश्वराय सदासवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवेशे दिशाञ्जवदजे नमो नमो वृक्षेभ्यो हरिकेशभ्यः पशूनां नम वदजे नमो नमो षत्विञ्जराय तिश्रीमते पथिनां नम वदजे नमो नमो बब्लुषाय व्याधिनेन्नाम् नम वदजे नमो नमो हरिकेशाय पवीतने पुष्टानां वदजे नमो नमो भवस्य हेत्यै जगदम्बये नमो नमो रुद्राय तथा विने क्षत्राणां नम नमो, नम नमो, नम नमो, नमो, नम नमो नम स्योताय हन्द्याय वनानां भजये नमो नमः रोहिताय स्तभजये रुक्षाणां भजये नमो नमो मन्द्रणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृत वसजे नमो नमो बुच्चैर्घोषाय क्रन्दयते वसजे नमो नमो कृष्णवीताय धावते वसजे नमः नमः सहमानायनि व्याधिन आ व्याधिने नानाम्बतजे नमो नमो कपुभायिनि शृङ्गिनेस्तेनाम् पतये नमो नमो निषङ्गिन इष दमते तस्कराणाम्बतये नमो नमो वञ्चते परिवञ्चतेऽस्त्वायूनांतजे नमो नमो निचारवे परधरा आरण्यानां वतजे नमो नमो नमोऽस्कृकाविभ्यो जघागंसभ्यो मुष्णदाम्बजे नमो नमो शमभ्यो नक्तम् चरण व्याह प्रगंता नमो नमो उष्णिष्णे के चराजा गलंचा नम पतये नमो नमः ईशम अभ्यादन्व नमो नमो आधन्वाने व्याह प्रजदधाने नमो नमो आशिष्ट्यो वित्रयम भिष्चव नमो नमः स्प्रभ्यो विद्याभिष्चव नमो नमो आसीने भिस्तयानीम भिस्तव नमो नम प्रभ्यो जाग्रतम भिस्तव नमो नमो चिष्टो धावि नमो नम स््य सभापदिस्व नमो अश्वेभ्य अश्ेह्यो हस्वदि नम नमो भवाय चुद्रा च नम शर्वाय च पशुपत नमो नीलग्रीवाय च च नमकवर्ध्यने च युक्तकेशाय च नमःसहस्राक्षाय च शतधन्वने शतधन्ध्वने जनमोऽगिरिशाय च शिविभित्ताय जनमो मेधस्तमाय शेषुमदे जनमोऽहस्वाय च वामनाय च नमो बृहदे जबर्षि यजे जनम हृद्धाय च संहृध्वने जनमो अग्रिजाय च प्रथमाय च नमः आसवे च जराय च नम शीघ्रजा चेव्याय च नम ऊर्मिया वस्म्याय चम श्राधस्याय चवीप्याय नमो ज्येष्ठा चनिष्ठा च नम पूर्वजा चरजा च नमो मध्यमाय च प्रगलभाय नमो जघनियाय चुझ्नजा च नम च परजसर्या यजा नमो यम्या यजा केम्या यजा नमः अर्हर्या यजा कल्या यजा नमस्लोक्या यजा आवसा अन्या यजा नमः अन्या यजा कक्ष्या यजा नमस्स्रवा यजा परजस्रवा यजा नमः हाशुशिना यजा श्रद्धा यजा नमः नमो यजा वा बिल्दादे कवचिनेज नम स्रव्याजे चम पाग सव्याय्याय नम सजत हरियाय नमो लोप्यायचो लप्याय नम ऊर्म्याय चूर्म्याज नम्पर्नायचपर्णव्याय च नमोपगर चा बघते च नम प्रक्षददे च नमो भक्तिरिकेभ्यो देवानपुं हृदयेभ्यो नमो विक्षिणकेभ्यो नमो विचिन्वत्केभ्यो नम आ निरहतेभ्यो नीभक्केभ्यः द्रापे अन्धतत्पदे दरिन्द्रनीलोहिताम् एषां पुरुषाणां येषां पशूनां भेर्मा नमो येषाम्

मृळानरुद्राचनर्मयस्कृ दीक्षयध्वीराय दमधा विधेमते हश्चिञ्जयाश्च मनराजे तदस्य वरिन्द्र वतरुद्रप्रणीतो माना महान्तमधमानोर्भवं मानवक्षन्द मत मानावधे पितरं

तेजः गम दत्रया जने वदन दानदनसि अस्मिन्न चर्नवेन्द्रिक्षे भवाधि नीलग्रीवासि दिगंधा सर्वाधाक्षमाचज नीलग्रीवासि दिगंधा जगम रुद्र उपस्रिता हे ऋक्ष नीलग्रीव विलोहिसा ये भूता नामजविषय विसगासक वर्धिना ये अन्ये सेवेबिद्यन देवात्रे सेवेबदा जनानो ये बधां बधरक्षो या ऐलं ब्रदा ये व्युदा है ये अध्य दे अत्तानप्रजनं देश रकाबंदो निशंगिना है दिशा रत्राविदस्तेरे तेशा कंदस्त्रयो जनी वा धनवानितं भजि नमोरद्रेम भ्यो ए प्रसेवियां हे हेन्दरिख्येयधिपेषा मन्नं वाचो वरे शमिषमस्तेभ्यो दशप्राचेदश दक्षिणा दशप्रचीदे दशा दशादिचेत च अर्थास्तेभ्यो लभस्तेन मळयन् दतेऽयं धिनद्वेष्ठितं वाजम्भेजामि त्र्यम्बकं यजामहे सगन्धिं पुष्टिवर्धनम् ऊारकम बंधनान्म्तोर्मुख्ये यमृता आसू यो ऋद्रो अनौ यसूय ओषधीशयो रुद्र विश्वा भवनिषदस्मेद्रा नमोस्तु तमु स्नेजस्वो विश्व यक्ष महेशो नमसा रुद्रम नमार्देव अजम्मे अस्तो भगवान अजम्मे भगवत्तर है अजम्मे विस्तरे सजो अजम्म स्वाभिमर्शन है एते हस्त्रमज्जं बासामृत्यारम्त्या यहं तबे तान एक्नस्य माया यासरवानव येजामह मर्चेवे मृत्यवे मर्चेवे प्राणनाम ग्रंथिद्राम विषांतक तेनाप्यायस्व नमो रुद्रा विष्णवे मृत्यामे बाहि नमो रुद्रा विष्णवे मृत्यामे बाहि नमो रुद्रा विष्णवे